Then there you write. After your name, you write chapter 5. Where chat box? Not chat box. Participants. When you have put on your name, isn't it? When you have written your name, next to the name, you have to write chapter 5. Okay. Sita Ramaswamy, will you please do Mangalacharan? Hare Krishna Mataji. Sita Ramaswamy. Mataji, shall we start? Yeah, at 10 o'clock we have to start, na Mataji? Yes. So I will start the Mangalacharan and Gita Mahatmya. That only I'm saying. Okay. I think I was on mute. Sorry, Mataji. Okay. Yeah. Hare Krishna. Hare Krishna. Om Shri Paramatmane Namaha. Om Ajnanatimirandasya Jnanashalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Om Shri Chaitanya Manobhishtam Stapitam Yena Bhutale Swayam Rupa Kadhamayam Dadati Swapadantikam Vandeham Shri Guru Shri Yuttapada Kamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sagana Raghunatanvitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sagana Lalita Shri Vishakhanvitam He Krishna Karuna Sindhu Deenabandhu Jagatpati Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Rishabhanu Sute Devi Pranamami Haripriye Vancha Kalpataru Vyascha Kripa Sindhubhya Evacha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha Namo Vishnu Padaya Krishna Preshtaya Bhutale Srimate Bhakti Vedanta Swamin Iti Namine Namaste Saraswate Devi Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine Jaya Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadara Srivasadi Gaura Bhakta Vrinda Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna. Now we'll do Gita Mahatmyam by Sri Adi Shankaracharya. All glories to our Guru Parampara and glories to our Gurus, our founder Acharya, His Divine Grace, A.C. Bhaktivedanta Swami Srila Prabhupada, His Holiness Guru Maharaj Jayapataka Swami, and our temple president, His Grace Namanishta Das. Bhagavad Gita Mahatmya by Adi Shankaracharya. Next one. Gita Shastram idam punyam yappate prayatha puman Vishnu padam avapnoti bhaya shokadi varjitaha. One who, with a regulated mind, recites with devotion the Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from the mundane qualities based on fear and lamentation. Gita-dhyayanashīlasya pranayama-parasya cha naiva santi papani purva-janma krithani cha. If one reads Bhagavad Gita very sincerely with all seriousness, then by the grace of the Lord, the reaction of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine Sakrit Geetamrita Snanam Samsara Malanashanam. One may cleanse himself daily by taking a bath in water.
But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugit Kartavya Kim Anye Sastra Vistaraihi Yasvayam Padmanabhasya Mukha Padmad Vinishrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it's not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice, because it is the essence of all Vedic literature, and especially it is spoken by the Supreme Personality of Godhead. Bharatamrit sarvasvam Vishnu vaktrad vinishritam Gita gangodakam pitva punarjanmana vidyate. By drinking the Ganges water of the Gita, divine quintessence of the Mahabharata, emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Sarvopanishado gavo dogdha gopalanandanaha Partho vatsa sudhirbhoktha dugdham gitamritam mahat. All the Upanishads are that like a cow, and the milker of the cow is Lord Shri Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of the Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and enjoyers of that milk. Ekam shastram devaki putra gitam eko devo devaki putra eva eko mantras tasya namani yani karmapyekam tasya devasya seva. There need be only one holy scripture, the divine Gita sung by Lord Shri Krishna. Only one worshipable Lord, Lord Shri Krishna. Only one mantra, his holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And only one duty, devotional service unto that supreme worshipable Lord, Sri Krishna. Hare Krishna. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, everyone. Welcome to the Bhagavad Gita chanting. Hare Krishna. Hare Krishna, Hare Krishna, Krishna Krishna. Thank you, Mataji. Hare Krishna, everyone. There are 3 minutes more till by the time we'll chant Hare Krishna, everyone. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Rama, Hare Krishna, Krishna Krishna, Hare Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna, Hare Hare Rama, Rama Rama, Hare Hare. Krishna Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare.
हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण कृष्णा हरे Krishna कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम कृष्ण कृष्ण हरे कृष्ण हरे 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 राम हरे हरे राम राम हरे राम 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 हरे राम हरे राम हरे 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 कृष्णा कृष्ण हरे हरे कृष्ण कृष्ण हरे कृष्ण हरे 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 राम हरे राम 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 हरे राम राम हरे राम राम कृष्णा हरे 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 कृष्ण हरे कृष्ण हरे हरे कृष्ण हरे राम Krishna Krishna Hare Hare हरे राम हरे राम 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 हरे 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 कृष्ण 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 हरे हरे कृष्ण हरे कृष्ण हरे राम कृष्ण हरे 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 राम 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 हरे हरे कृष्ण हरे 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 राम कृष्ण राम कृष्ण राम हरे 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 राम कृष्ण हरे राम कृष्ण राम कृष्ण हरे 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 कृष्ण राम राम कृष्ण हरे कृष्ण हरे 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 कृष्ण कृष्ण हरे हरे राम कृष्ण कृष्ण हरे राम राम हरे राम हरे राम हरे हरे राम हरे राम कृष्ण हरे हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे कृष्ण हरे हरे राम हरे हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे राम राम हरे राम राम हरे हरे कृष्ण हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 कृष्णा हरे एवरीवन कृष्ण Krishna कृष्ण Krishna हरे राम हरे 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 राम राम हरे हरे कृष्णा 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 हरे हरे Hare Krishna. Now we'll start with chapter 1. The reciter's name is Akinnapalli. Mataji, will you please unmute yourself? Hare Krishna Yes, Mataji. you can start, Mataji. Yes. Hare Krishna. Can I start Mataji? Yes, Mataji. Mm. ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता स्थः प्रथमोऽध्यायः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशिराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः
पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सद्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणाम् हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथः व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नो राज्यं भोगाः सुखानि च तैमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्याः पितरः पुत्रास्तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतान् आततायिनः तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषम्
मित्रद्रोहे च पातकम् कथन्न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतं दोषम् प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः सङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुम अहो बत महत्पापम् कथं व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ॐ कृष्ण कृष्ण हरे श्रीकृष्णार्पणमस्तु। हरे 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 कृष्ण राम कृष्ण हरे कृष्ण राम हरे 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 राम राम हरे हरे राम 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 हरे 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 राम कृष्ण हरे कृष्ण राम कृष्ण राम हरे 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 राम हरे हरे राम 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 हरे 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 राम कृष्ण हरे हरे राम कृष्ण राम कृष्ण हरे कृष्ण हरे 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 राम हरे राम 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 हरे हरे Hare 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 Rama Hare Rama, Rama Hare Rama Hare Hare Hare. Chapter 2. K. Sunita. Unmute Mataji. हरे कृष्ण हरे कृष्ण Hare Krishna. टॉर्चेस ओम ओम श्री परमात्मने नमः अथ द्वितीयोऽध्याय हरे कृष्ण ओम श्री परमात्मने नमः अथ द्वितीयोऽध्यायः सांख्ययोगः संजय उवाच ततं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयश्चान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नं न हि प्रपत्स्यामि ममापनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम्
अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं। सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योच्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विसीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादां च भाषसे गतासून गतासूञ्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनातिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां तितिक्षस्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कच्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। य एवं वेत्ति हन्तारं यच्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं य एवमजमव्ययम्। कथं स पुरुषः पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते। तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं न मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कच्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कच्चित्। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि। धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्। अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते।
भयाद्रणादुरपरतं मंशन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादाञ्च बहून् वदिष्यन्ति तवाहिताः निन्दं तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। Hare Krishna Mataji. हरे कृष्ण। Next one is Biswajit Vaidya, 37 to 72. Biswajit Vaidya. अगर आप ज्वाइन नहीं हो सकते तो प्लीज दूसरों को मिल सकता है ना, इसके लिए पहले आप माता जी जो अलॉट करती है उसको आप बोलना चाहिए कि मैं नहीं आ सकता हूँ, दूसरों को दीजिए। unnecessarily we are wasting the time. Sorry. Okay, he is not available. Hare Krishna Mataji. Yes. Can I read? What is your name, please? My name is Venkatramana Mataji. Prabhuji, as per the rules and regulations, we can't give to others. That's why I have openly stated that before allotment, when you get the allotment, immediately you have to tell you are present or not. In the meantime, we can't allot anyone. That is the reason. So the videos are asked for that, for the chanting. Okay, Mataji. Okay, Mataji. Sorry, Prabhuji. Sorry. Mataji, what you can do, Mataji? Yes. Mataji, one small suggestion. What you can do is that before we start the recitation, you take the presence of those who have been engaged for chanting for recitation of the slokas. So that only, not everybody joins on the same. No, if they're not there, we can have some other arrangement also, because otherwise, unnecessarily it is a kind of surprise, no? So better to take their attendance so that it is confirmed that they are participating. Okay, thank you. Hare Krishna Mataji. Hare Krishna. Okay. Swati Mataji, shall I take? Yeah, you can. Hare Krishna. हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसि महीम् तस्मादुत्तिष्ठ कौन्तेय उत्थाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयो ततो युद्धाय युज्यस्व नैनं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यावायो न विद्यते स्वल्पम् अप्यस्य धर्मस्य त्रायते महतो भयात् व्यवस्थायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखह्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यवपस्थितः वेदवादरथा पार्थ नान्यदस्तीति वादिनः कामात्मना स्वर्गपराः जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्य प्रसक्तानां तयापहृतचेतसां व्यवस्थायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावान् अर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः
मा ते सङ्गोऽस्त्वकर्मणि योगस्तः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा भन्तासि निर्वेदम् श्रोतवस्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तथा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितद्धि किं प्रभासेत किम् आसीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यथा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मनस्तुष्टः स्थितप्रज्ञस्य दोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते छायम् कूर्मो नाङ्गीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तासीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवशैर्विदेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयन्तः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी
यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानामचलप्रतिष्ठां समुद्रमाप प्रवशन्ति यद्वत् तद्वत् कामयं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामयः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वस्यामन्तकालेऽपि ब्रह्म निर्वाणमृच्छति। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा हरे कृष्णा कृष्णा कृष्ण हरे हरे राम हरे राम राम हरे राम हरे राम हरे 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 कृष्णा हरे हरे राम कृष्ण हरे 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 राम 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 कृष्ण हरे हरे कृष्ण हरे हरे राम हरे हरे राम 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 हरे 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 राम हरे राम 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 हरे कृष्णा हरे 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 राम कृष्णा कृष्णा हरे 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 राम हरे राम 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 हरे हरे। सरला देवी माता जी, अनम्यूट प्लीज। हरे कृष्ण माताजी। हरे ओम कृष्ण। नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ज्ञायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तः सङ्गसमाचरन्। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष गोस्त्विष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैदत्ता न प्रदायेभ्यो ये यो भुङ्क्ते स्तेन एव सः। यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति।
यस्मात् स्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित् ध्यर्तव्यपाश्रयः तस्मादत्सक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्वाद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानं कर्म संघिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेः गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् न कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निरासी निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यते तेऽपि कर्मभिः एत्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेः ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ हस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवान् उवाच काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेन म्रियते वह्निः यथा दर्शो मलेन च यथोल्पेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येह ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम द्वितीयोऽध्यायः।
हरे कृष्णा हरे कृष्णा कृष्ण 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 हरे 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 राम राम हरे राम हरे राम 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 हरे राम हरे हरे श्री हरे कृष्ण कृष्ण हरे हरे कृष्ण हरे कृष्ण राम कृष्ण हरे राम हरे राम हरे हरे राम हरे हरे राम हरे राम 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 हरे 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 राम श्री हरे राम कृष्ण राम हरे राम हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम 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 हरे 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 हरे। और जय महालक्ष्मी अनम्यूट कीजिए माता जी। यस ओम श्री परमात्मने नमः। ज्ञान कर्मण संन्यास योगः। श्री भगवानुवाच इमं विवस्वते योगं प्राप्तवानहमव्ययम् विवस्वान्मणवे प्राह मनुरिक्ष्वाहवेह ब्रवीत् एवं परम्परा प्राप्तं इमं राजर्षयो विदुः सह कालेन महता योगो नष्टः परन्दभ स एवायं मया तेत्य योः प्रोक्तः पुरातनः भक्तोऽसि मे सकाशेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं परदो भवदो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयं तुमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि धर्माणि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन्नव्ययात्मा भूतानाम् ईश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवम् मायया यदा यदा हि धर्मस्य ग्लानिर्भवति भवति भारत भारतः अभ्युत्थानम् अधर्मस्य अभ्युत्थानमधर्मस्य तदात्मानं तदात्मानं सृजाम्यहम् सृजाम्यहम् परित्राणाय साधूनां विनाशाय सदुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च ते दिव्यं योगं वेति तत्त्वतः त्यक्त्वा देवं पुनर्जन्म नैति मां सोऽधि अर्जुन विदराह भयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यदा मां प्रपद्यन्ते तां सदैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वजः काङ्क्षन्त कर्माणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजाम् चातुर्वर्ण्यं महाशिष्टं गुणकर्म विपाक च तस्य कर्तारमभिमां विद्यकर्तारम् अव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मे फले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः गुरुकर्मैव तस्मात् त्वं पूर्वै पूर्वतरं धृतं किं कर्म अकर्मेति कवयो अप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे सुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मस्य पश्येत अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्त कृष्ण कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पविवर्जिता ज्ञानाग्नितप्तकर्माणां तमाहु पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराशयः कर्मण्यविप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराचिर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्मिषं यत्र चालावसन्तुष्टो द्वन्द्वातीतो विभस्वरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञयाचरतः कर्मं समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्महुतं ब्रह्मैव देह गन्तव्यं
ब्रह्मकर्म समाधिना दैवमामेवा परे यज्ञं योगिना पर्युपासते ब्रह्माप्नौ अपरे यज्ञं यज्ञेनैवो बहुजुह्वति श्रोत्राणि इन्द्रियाण्ये सम्यक् माणिषु जुह्वति सप्तातिं विषयाणन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसमययोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथा परे स्वाध्याय ज्ञानयज्ञा च यदय संसितौ वृदाः अबाणे जुह्वति प्राणं प्राणे पाणं तथा परे प्राणपाणकदिरुत्वा प्राणायामपरायणाः अपरे निरदाहार प्राणन् प्राणेषु जुह्वति सर्वोऽप्यते यज्ञविदो यज्ञशपितकल्मुषाः यज्ञशिष्टामृतो भुजो यान्ति ब्रह्मसनातनं नायं लोकोऽस्य यज्ञस्य कुतोऽन्य कुरु सत्तम एवं बहुविधा यज्ञा विदधा ब्रह्मणो मुखे कर्मणान् विजितान् सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञ परन्तप सर्वं कर्माखिलं पार्थ ज्ञानपरिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः ये ज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण तद्दक्ष्यात्मन्यतो मयि अभिचेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लनैवेव वृजिनं सन्तरिष्यति यदैतांसि समुद्योक्तिर्भस्मसात् गुरुदेर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् गुरुदे तदा न हि ज्ञानेन शत्रुसं पवित्रं इह विद्यते तत्स्वयं योः संसिद्धः कालेनात्मनि विन्दति श्रद्धवान् लभते ज्ञानं तत्पर संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् असिरेणाधिगच्छति अज्ञात् श्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं कृष्णं ज्ञानासिनात्मनः सित्वैनं संशयं योग आदिष्टोत्तिष्ठ भारत ओम श्री भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्मन्यासो कर्म संन्यास योगो नाम चतुर्थोऽध्यायः हरे कृष्णा Hare हरे Krishna, Hare कृष्णा Krishna, कृष्ण Krishna कृष्ण Krishna, हरे Hare हरे Hare, Rama Rama Rama, Hare Rama Rama, Rama, Rama Hare Rama, Hare, Hare Rama, Hare Rama, Hare Rama Hare, Rama, Hare हरे Hare. Rama Hare Hare Rama, Hare, Krishna, Rama Hare Rama, Krishna, Hare Rama Krishna Rama Hare, Krishna, Rama, Rama Hare Hare Rama, Hare, Hare. Rama Rama, Hare Hare Rama, Hare, Hare Rama, Hare Rama Krishna Hare, Krishna Rama, Krishna Hare Hare Hare. Rama Hare, Rama, Hare Krishna, Rama, Hare Hare Rama, Krishna, Rama Rama, Krishna Hare Krishna, Hare. Hare Hare. Hare Rama, Rama Hare Hare Rama, Hare Rama Hare Rama, Krishna Hare Krishna Hare Krishna Krishna Hare. Hare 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 Rama Hare Rama Hare Hare Hare, Rama Rama Hare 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 Rama, Rama Rama, Hare Hare, Rama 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 Hare Hare Krishna, Hare Hare. Nath. हरे कृष्ण माता जी। हरे कृष्ण माता जी। ओम नमो हरे कृष्ण माता जी। ओम नमो भगवते। कैन यू हियर मी माता जी? Yes, Prabhuji, you can start. ओम नमो भगवते वासुदेवाय। अथ पंचमोऽध्यायः संन्यासयोगः। अर्जुनोवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यश्रेय एतयोरेकं तन्मे ब्रूहि सुचितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च श्रेयस्सकरावुभो तयोस्तु कर्मसन्न्यास्यात् कर्मयोगो विशिष्यते।
ज्ञेयस नित्यसन्न्यासी यो न देष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुगं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथक् प्रवदन्ति न पण्डिताः एकमप्यास्तिद सम्यक् उभयोर्विन्दते फलं यस्साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च य पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित् पश्यन् शृण्यन् स्पृशन् सुग्नन् अस्नन् गच्छन् स्वपन् स्वसन् प्लवन् विसजन् गृह्णन् उन्मीषन्नि मिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मण्याध्याय कर्माणि सङ्गं त्यक्ता करोति य लिप्यतेन स पापेन पद्मपत्रे विभासितां कायेन मनसा बुद्ध्या केवलैरिन्द्रियैर्पदे योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा अशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तकामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यास्यास्ते सुखं वशी नवद्वारे पुरीदेहे नैव कुर्वन् न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभो न कर्मफलं योग संयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं नैचैव सुकृतं विभो अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानम् अज्ञानं प्रकाशयति तत्परं तद्बोधयस्तदत्मानं तन्निष्ठा सत्परायणा गच्छन्त पुनरावृत्ति ज्ञाननिर्धूतकल्मषाः विद्या विनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनी चैव शपाके च पंडिता समदर्शना इहे सर्जित सर्गो येषां सामे स्थितं मनः निर्दोषिं हि समं कर्म तस्मात् ब्रह्मणि ते स्थिता न प्रहस्येत् प्रियं पाप्य उज्जित्येत् पापया प्रियं स्थिरबुद्धिर्सम्मूढो ब्रह्मणि स्थिता बाह्यस्पृश्येषितात्माना यदात्मानि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुगक्षय मनुष्णदे ये हि संस्पर्शजा भोगा खयोनेय एव ते आद्यन्तवन्त कौन्तेय तेषु रमते बुधः शक्नोति हैव यस्सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं संयुक्त सुखी नरः योऽन्तसुखो नरात्मा तदा दोर्ज्योतिरेव स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाण विषया क्षीणकल्मषा छिन्न द्वैतायदात्माना सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभिधो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा महिर्बाहुं चक्षुश्चैवान्तरे भ्रुवो प्राणापानौ समो कृत्वा नासाभ्यान्तरचारणौ यदेन्द्रियो मनो बुद्धिर्निर्मोक्षपरायणः विगदेच्छाभियोगोय तदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंन्यासे सन्न्यासयोगो नाम पंचमोऽध्यायः श्रीकृष्णार्पणमस्तु हरे हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे कृष्ण हरे हरे राम राम हरे हरे राम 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 हरे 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 कृष्ण हरे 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 राम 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 हरे राम हरे हरे राम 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 हरे हरे कृष्ण हरे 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 राम कृष्ण हरे राम राम हरे राम हरे कृष्णा हरे हरे राम कृष्णा हरे हरे राम कृष्णा राम हरे राम राम हरे हरे कृष्ण राम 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 हरे हरे कृष्ण माता जी।
माताजी। ओम श्री कृष्ण परब्रह्मणे नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स संन्यासी च योगी च न निरग्निर्न चाक्रियः। यं संन्यासमिति प्राहुः योगं तं विद्धि पाण्डव। न ह्यः सन्न्यस्तसङ्कल्पो योगी भवति कच्छन। आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव कर्मकारणमुच्यते। यदा हीनेन्द्रियेषु कर्मत्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानम् आत्मानमवसादयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाजितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनप्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तदा मानापमानयोः। ज्ञानात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समलोष्टात्मकाञ्चन यस्तद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिः विशिष्यते। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः। एकाकीयत चित्तात्मा निराशीरपरिग्रहः। शुचौ ते प्रतिष्ठाप्य स्थिरमासनमात्मनः। नात्युत्थितं नातिनीचं चैलाजिनकुशोत्तरम्। तत्रैकाग्रं मनः कृत्वा चित्तेन्द्रियक्रियः। उपविश्यासने युञ्ज्यात् योगमात्मा विशुद्धये। समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः। सम्प्रीत्य नासिकाग्रं स्वं यच्चावनवलोकयन्। प्रशान्तात्मा विगतः ब्रह्मचारी व्रते स्थितः। मनः संयम्य मच्चित्तो युक्त आसीत मत्परः। युञ्जन्नेवं सदात्मानं योगी नियतमानसः। शान्तिं निर्वाणपरमां मत्तं तामधिगच्छति। स्नातस्तु योगोऽस्ति न चैकान्तमनस्नतः। न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यथा विनियतं चित्तं मन्येवावतिष्ठते। निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता। योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यत्रो परमते चित्तं निरुद्धं योगसेवया। यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं। वेत्ति यत्र न चैवायं स्थितच्चलति तत्त्वतः। यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते। तं विद्या दुःखसंयोगवियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा। संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः। मनसैवेन्द्रियग्रामं विनियम्य समं ततः। शनैरुपरमेत् बुद्ध्या धृतिगृहीतया। आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत्। यतो निच्चरति मनश्चञ्चलमस्थिरं। ततस्ततो नियम्यैतत् आत्मन्येवावशं नयेत्। प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम्। उपैति शान्तरजसं ब्रह्मभूतामकल्मषम्। युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः। सुखेन ब्रह्म संस्पर्शम् अच्छं तं सुखमश्नुते।
सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा याति वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमादी बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिवासु दुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्रापा इति मे मतिः पश्यात्मना तु यतता शक्यो वाप्तुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्छिन्नो भयविप्रश्नः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपदि एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्तानाह्युपपद्यते श्रीभगवानुवाच पार्था नैवेह नामुत्थ विनाशस्तस्य विज्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्याकृतां लोकान् उषित्वा शाश्वतीं समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोको जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् यतते च ततो भूयः संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवसोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाध्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽसीमतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मध्यतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः हरे कृष्ण हरे कृष्ण हरे कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे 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 कृष्ण हरे हरे राम हरे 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 कृष्ण राम हरे राम कृष्ण राम कृष्ण कृष्ण हरे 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 राम राम कृष्ण राम हरे कृष्ण हरे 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 राम हरे राम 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 हरे हरे Chapter 7, Sri Deepa Mataji. Unmute, please. हरे कृष्ण माताजी। Hare Krishna. ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। श्री ज्ञान विज्ञान योगः। श्री भगवानुवाच मय्यासक्त मनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु
ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ज्ञात्वनेह भूयोः यज्ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरश्चदाम् अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेधं धार्यते जगत् एतद्योनीनि भूतानि सर्वाण्येत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं ऋषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त ये वेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैः येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययं दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया प्रहृतज्ञानाम् आसुरं भावमाश्रितः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानीत्मात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विदधाम्यहं सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवं तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि च अर्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परं तप येषां त्वन्दगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः
जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्ण कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे कृष्ण हरे हरे कृष्ण हरे कृष्ण हरे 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 राम हरे हरे राम कृष्ण हरे हरे राम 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 हरे राम राम हरे राम हरे राम हरे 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 कृष्ण हरे Chapter 8, Aruna Shri Mataji. हरे कृष्ण माताजी। ओम नमो भगवते वासुदेवाय। अथ अष्टमोऽध्यायः अक्षरपरब्रह्मयोगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वरा अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनाल्लोकाः पुनरावर्ति मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात्तु भावोऽन्यः अव्यक्तो व्यक्ताः सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिम्
यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरपरब्रह्मयोगो नाम अष्टमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे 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 राम हरे हरे राम हरे राम राम हरे हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे राम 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 हरे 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 राम राम हरे लाइन विजय कुमारी माता जी, अनम्यूट माता जी। हरे कृष्ण माता जी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। श्रीमद् भगवद्गीता अथ नवमोऽध्यायः राजविद्या राजगुह्य योगः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि अनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे अशुभात् राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधाना पुरुषा धर्मस्यास्य परन्तपा अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्मणि मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं देशवस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वर्यम् भूतकृत् न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मस्तानि यदि उपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विश्रामि पुनः पुनः भूतग्रामम् इमं कृष्णम् अवश्यं प्रकृतिर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनं जया उदासीनवद् आसीनम् असक्तं तेषु कर्मसु मया दीक्षेण प्रकृति सूयते सा चराचरम् हेतुना अनेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढा मानुषीं तनुमाश्रितं परं भावम् अजानन्दो मम भूतमहेश्वरम् मोघाशा मोघकर्माणो मोहज्ञानाविषेचसः राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजन्ति अनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो माम् एतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते
एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतु अहं यज्ञ स्वधाहम् अहमौषधम् मन्त्रोऽहम् अहमेवाज्यम् अहम् अग्निरहं हुतम् पिताहम् अस्य जगतो माधा पितामहः वेद्यं पवित्रम् ओङ्कार रक्षामायजुरेव च यदर्भर्ता प्रभुः साक्षी निवास शरणं सुहृत् प्रभव प्रलयस्थानं निदानं बीजम् अव्ययम् तबामि अहमहं वर्षं निगृह्णामि उत्सृजामि च अमृतं चैव मृत्यु च सदसच्चाहमर्जुन त्रैविद्या मां सोमपापूत पापा यश्चरिष्ठा स्वर्गतिं प्रार्थयन्ते ते पुण्यम् आसाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान्ति देवभोगान् ते ततं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्यमर्थलोकं विशन्ति एकं त्रयी धर्मम् अनुप्रपन्ना गदागदं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषामित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये पुण्यदेवता भक्ता यजन्ते श्रद्धया निधाः तेऽपि मामेव कौन्तेय यजन्ति अविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन अधच्छवन्ति ते यान्ति देवव्रता देवान् पितृयान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयदात्मनः यत्करोषि यत् अश्नासि यज्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत्कुरुषा मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे दोषोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अभिचेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्या सम्यक् वर्षितो हि सः क्षिप्रं भवति धर्मात्मा शस्यो शान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यते मां हि पार्थ व्यपाश्रित्य येभिः स्युपाभयोनयः स्त्रियो वैश्यास्तथा शूद्रा तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयोस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामेवैषसि युक्तैव आत्मानं मत्परायणः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजगुह्ययोगो नाम नवमोऽध्यायः सर्वं Hare Krishna, कृष्णार्पणमस्तु। Hare Krishna, Krishna Krishna, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna, Krishna Hare Krishna, Hare Hare, Hare Hare Rama, Hare Hare Rama, Rama, Rama Rama Rama, Rama, Hare Hare Hare, Hare Rama, Hare Rama Krishna, Hare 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 Krishna, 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 Hare Krishna Hare, Krishna, Hare Rama, Hare Hare Rama, Rama, Hare Rama Hare, Rama, Hare Hare, Rama Hare Rama, Rama Rama Hare Hare Rama, Hare Rama, Rama Rama, Hare Hare. and Parla Radha. Unmute Mataji. हरे कृष्ण माता जी। Hare Krishna. ओम श्री कृष्ण परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच
भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं च भयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः एतां विभूतिं योगञ्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुद्धा भावसमन्विताः मच्चित्ता मद्गदप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वताम् अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान दानवाः स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तमं भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृणुतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुः शिखरिणामहं पुरोधसाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहम्
पितॄणामर्यमा चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम् मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामश्चस्त्रभृतामहम् झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालः धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः द्यूतं छलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनमप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्याणां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तोद्देशतः प्रोक्तः विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंससम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्ण हरे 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 राम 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 हरे राम हरे राम राम कृष्ण हरे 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 राम राम हरे हरे कृष्ण हरे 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 राम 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 हरे हरे राम राम हरे हरे कृष्ण कृष्ण हरे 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 राम राम राम। Voice Lakshmi Mataji, chapter 11. Yes. Unmute. Nagaveni Mataji, can you? Hare Krishna Mataji. Acha, Hare okay. Krishna We'll Mataji. wait. Wait 1 minute, Mataji. Okay. Mataji, it's okay. We'll continue. Yeah. I'll speak to her. Okay. Hare Krishna Mataji. Yes, start Mataji. You can start, Mataji. ओम नमो भगवते वासुदेवाय ओम श्री कृष्ण परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूप दर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्म संज्ञितं यत्पयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया तत्त्वः कमलपत्राक्ष महात्म्यमपि चाव्ययम् एतमेतत् एवमेतत् यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवान् उवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत
इहैकस्तं जगत्कृष्णं पश्याद्य सचराचरं मम देहे गुडाकेश यच्छान्य द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकधा अपश्यद्देव देवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः पश्यामि देवांस्ततदेव देहे सर्वांस्तथा भूतविशेषशङ्खान् ब्रह्मानमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्काद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुतास्य वक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावा पृथिव्योरिदिमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचित् भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपादं बहुदरं दंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमे च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाना विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः
लेलिह्यसेग्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं वासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यथिष्ठा युध्यस्व जेतासि रणे सपत्नान् संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्येपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य स्थाने अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रकृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवासा त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्थासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणस्य शाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् तत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोसि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासार्थमसत्कृतोऽसि विहारशय्यासन भोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वाम् अहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽस्तभ्यधिकः कुतोऽन्यो लोकत्रयेभ्यः प्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वाम् अहमीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवान् उवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपस्यक्याहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृङ्ममेधं व्यपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुसं रूपं
तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवान् उवाच सुदर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः हरे कृष्ण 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 हरे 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 राम हरे राम हरे राम हरे राम कृष्ण राम हरे हरे कृष्ण कृष्ण हरे कृष्ण हरे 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 राम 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 हरे हरे राम हरे हरे राम कृष्ण राम हरे राम हरे राम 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 हरे राम हरे हरे राम हरे राम राम हरे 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 कृष्ण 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 हरे कृष्ण हरे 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 राम हरे हरे राम राम हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम हरे राम हरे हरे राम हरे राम हरे कृष्ण हरे हरे राम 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 हरे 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 राम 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 हरे हरे चैप्टर 12 राचूरी राघवेंद्र राव हरे कृष्णा राचूरी राघवेंद्र राव not available. ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम श्री परमात्मने नमः अर्जुन उवाच द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः श्रीभगवानुवाच मया वेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतः ते मे युक्ततमा मताः ये त्वक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गम् अचिन्त्यं च कुतस्थम् अचलं ध्रुवम् संयामेन्द्रियग्रामं सर्वत्र बुद्धयः ते प्राप्नुवन्ति मामेव ते रताः क्लेशोऽधिकातरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धरता मृत्युसंसारसागरात् भवामि
என்ன हरे कृष्णा माता जी, नो साउंड।
Hare Krishna. Everyone, there was some problem, so sorry for it. Hare Krishna. Hare Krishna, can you? Hare Krishna, Yes, Mataji. yes, yes. Now here. I will continue from 12.8. Hare Krishna. मय्या एव मना अधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः माम् इच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगम् आश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्र करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयः मयार्पिता मनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नोद्विचते लोको लोकान्नोद्विचते च यः हर्षामर्ष भयोद्वेगैर्मुक्तो य स च मे प्रियः अनेपक्षसुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भा परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर् भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः ओम तत्सद इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम 12ोऽध्यायः हरे हरे कृष्ण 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 हरे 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 राम हरे राम कृष्ण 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 हरे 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 राम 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 हरे हरे राम हरे हरे राम हरे हरे राम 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 हरे राम राम हरे राम हरे राम हरे हरे कृष्ण कृष्ण हरे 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 राम हरे हरे राम हरे राम हरे राम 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 हरे राम राम हरे राम हरे राम हरे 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 राम हरे राम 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 हरे हरे राम हरे राम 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 हरे हरे कृष्ण माता जी अनम्यूट माता जी यस हरे कृष्णा माता जी। हरे अथ कृष्ण त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृच्छ यद्विकारि यदश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक्
ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छाद्वेष सुखं दुःखं संखादश्चेदना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदं हित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिषङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत् तत् प्रवक्ष्यामि यत् ज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात्तदविज्ञेयं दूरस्थं चान्दिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तये तद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदः सद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना
अन्ये साङ्गेन योगेन कर्मयोगेन च परे अन्येत्येवमजानन्तः श्रुतो नेभ्य उपासते तेऽपि चादितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् संजायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि परदर्शभा समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यस्य विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतपृथक् भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायमव्यया शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः। Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Hare Rama, Rama, Hare Hare Rama, Rama, Rama Rama, Hare Hare, Hare Hare Hare, Krishna, Hare Rama, Hare Rama, Hare Rama Rama, Rama, Hare Hare Hare, Rama, Hare Rama Rama, Hare Hare, Hare Rama Hare, Rama, Hare Hare Rama, Hare, Hare Hare Rama, Rama Rama, Hare Hare. Rama, Hare Rama, Rama Rama, Hare Hare, Hare Hare. Unmute. हरे कृष्ण माताजी, हरे कृष्ण Start. माताजी। Hare Krishna. कृष्ण परमात्मने नमः। अदा चतुर्दशाध्यायः गुणत्रय विभागयोगः। श्रीभगवान् उवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिं विदो तदाह इदं ज्ञानम् उपाश्रित्य मम साधर्म्यमाहदाः सर्गे विनोपजायन्ते प्रलय न व्यदन्ति च मम योनिर्महत् ब्रह्मा तस्मिन् गर्भमतदाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सत्त्वं या सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्ममहद्योनि अहं बीजप्रदपिता सत्त्वं रजस्तम इति गुणा प्रवृत्तिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशम् अनामयम् सुखसङ्गेन पद्मादि ज्ञानसङ्गेन
चाणक रजोरागात्महं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानं तं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्चयति रजः कर्मणि भारत ज्ञानम् आवृत्य तु तमः प्रमादे सञ्चयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमः सत्त्वं रजस्तदा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपचायते ज्ञानं यथा तथा विद्यात् विवृद्धं सत्त्वम् इत्युत अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृते कुरुनन्दन यदा सत्त्वे प्रवृत्ते तु प्रलयं याति देहभृत् तदोतमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तदा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं सुदुःखम् अज्ञानं तमसः फलम् सत्त्वा सञ्चायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानम् एव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्ता अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणान् एतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गस्त्रिगुणानेतान् अतीतो भवति प्रभो किम् आचारः कथं चैतां स्त्रीगुणान् अधिवर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न त्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति उदासीनवतासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीत स उच्यते मांसयोग्यविचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रय विभाग योग नाम चतुर्दशोऽध्यायः। हरे कृष्णा कृष्ण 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 हरे कृष्ण हरे हरे कृष्ण हरे हरे कृष्ण राम कृष्ण कृष्ण हरे हरे राम हरे राम राम हरे राम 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 हरे हरे राम हरे राम हरे हरे कृष्ण हरे हरे कृष्ण कृष्ण हरे हरे राम हरे हरे राम राम हरे राम हरे राम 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 हरे हरे कृष्ण हरे हरे कृष्ण राम कृष्ण हरे कृष्ण हरे हरे राम कृष्ण राम हरे राम राम हरे हरे राम कृष्ण राम हरे राम राम हरे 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 राम हरे हरे कृष्ण राम राम हरे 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 राम हरे कृष्ण हरे कृष्ण हरे कृष्ण राम हरे हरे राम हरे हरे राम राम हरे राम राम हरे हरे। 15th कर्णकांति
Not available. Hare Krishna. Chapter 15. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Sri Paramatmane Namaha. Panchadashodhyayah. Sri Bhagavan Uvacha. Urdhva Moolamad Shakham Avaswatham Prahuravyayam Chandansi Yasya Paranani Yastam Veda Savedavid आदश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषया प्रवालाः आदश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्तेह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरुद्धमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भाषयते सूर्यः न शाशङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम मामैवांस जीवलोके जीवभूत सनातनः मनसस्थान्द्रियाणि कृतिस्थानि कर्षति शरीरं यद् अवाप्नोति याति वायुर्गन्धान् वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणम् एव च अधिष्ठाय मनश्चायं विषयान् उपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानां वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्त्योऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भाषयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्याहम् ओजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्न एव वेदादेव चाहम् द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षर सर्वाणि भूतानि कुतस्थोऽक्षर उच्यते उत्तम पुरुषस्त्वन्यः परमात्मेत्युद्धारत यो लोकत्रयमाविश्य बिभर् अतोऽस्मि च प्रतितः पुरुषोत्तमः यो मामेवम् असम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद् बुद्ध्वा बुद्धिमनः स्यात् कृतकृत्यश्च भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम
बोध्याय Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare Ram, Hare Ram, Hare Ram Ram, Ram, Hare Ram, Ram Ram, Hare Hare. Hare Ram, Ram Ram, Hare Ram, Hare Ram, Hare Ram Hare, Ram, Hare Ram, Hare Hare Hare, Ram, Ram Hare Ram. Krishna, Hare Krishna, Krishna Krishna, Hare Hare Ram, Hare Ram, Ram Ram, Hare Hare. Hare Ram, Hare Ram. Ram Ram Hare Hare. Mataji, unmute. Hare Krishna, everybody. Am I Hare audible? Krishna. Start, ma. Yes, yes. Start. Om Shri Paramatmane Namaha. अतः षोडशोऽध्यायः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधा त्यागशान्तिरपैशुनम् दया भूतेष्वलो लुप्त्वम् माधवं वीरचापलम् तेजा क्षमा धृति शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं च अभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धाय आसुरीमता माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डवा द्वौ सर्वलोकेऽस्मिन् दैव आसुर एव च दैवो विस्तर्श प्रोक्ताः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना विदुरासुरः न शौचं न अपि चाचारा न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगत् आहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहेतुकम् एतां दृष्टमवष्टभ्य नष्टात्मनो अल्पबुद्धयः प्रप्यन्तु विकर्माणः छाया जगतो हितः कामम् आश्रित्य दुष्पूरं दम्भमानम् अदान्वितः मोहाद्विहत्वसद्ग्राहान् प्रवर्तन्ते शुचिव्रतः चिन्ताम् अपरिमेयां च प्रलयान्तामुपाश्रितः कामुपभोगपरमा एतावत् इति निश्चितः आशापाशशतैर्बद्धः कामक्रोधपरायणः इहन्ते कामभोगार्थम् अन्ययेन अर्थसञ्चयान् इदम् अद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदम् अस्तीदमपि मे भविष्यति पुनर्धनम् असो मया हता शत्रु हर्निष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजन्वानस्मि पुण्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञानविमोहितः अनेकचित्तविभ्रान्ता मोहजालसमावृतः प्रसक्तकामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनं मानं मदान्वितः यजन्ते नाम यज्ञस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रितः मामात्मपरिदेहेषु प्रद्विषन्तो अभ्यसूयकः
तानहं दृशितासुरान् संसारेषु राधमान् क्षित्यजस्त्रशुभान् आशुरीषेव योनिषु आसुरीं योनि अपन्ना मूला जन्मनि जन्मनि मामाप्राप्यैव कौन्तेय ततो यान्ते धमां गतः नाशनम् आत्मनः कामक्रोधस्तथा लोभा तस्मादेतत्यं त्यजेत् एते विमुक्त कौन्तेय त्वमो द्वारे स्त्रीभिः नरः आचार्यात् आत्मना श्रेयस्ततो यति परां गतिम् या शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः न सा सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितः ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहारसि। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे देवी असुर संपद विभाग योगो नाम षोडशोऽध्यायः। हरे हरे कृष्ण हरे हरे कृष्ण हरे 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 कृष्ण हरे राम कृष्ण हरे कृष्ण हरे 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 राम हरे हरे राम हरे राम राम हरे राम हरे हरे कृष्ण हरे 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 कृष्ण राम हरे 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 कृष्ण हरे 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 राम कृष्ण हरे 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 राम कृष्ण राम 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 हरे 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 कृष्ण राम हरे राम हरे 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 राम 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 हरे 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 मीनाक्षी माता जी। मीनाक्षी माता जी, चैप्टर 17 अभी आप थी लेफ्ट ओवर। हरे कृष्णा मीनाक्षी माता जी। प्लीज ज्वाइन माता जी, अभी तो आप थी। अरे हरे कृष्णा। Just now she was there and now she is not responding. हरे कृष्णा। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। अर्जुन उवाच। सॉरी। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूप
सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धा स एव सः अशास्त्रविहितं युघोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामराग बलान्विताः कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदम् इमं शृणु आयुसत्त्वबलारोग्य सुख प्रीतिविवर्धनाः रस्या स्निग्धा स्थिरहृदया आहारा सात्विकप्रियाः कत्वं ललावण्यात्युष्ण तीक्ष्णरुक्ष विदाहिनः आहारा राजसश्रेष्ठा दुःखशोकमयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टम् अपि च मेद्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विद्धिदृष्टो य युज्यते यस्तव्यम् एवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थम् अपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विद्धिहीनम् अश्रष्टानं मन्त्रहीनम् अदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विज गुरुप्रज्ञा पूजानां शौचम् आर्जवं ब्रह्मचार्यम् अहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यासनं चैव वाङ्मयं तप उच्यते मन प्रसाद सौम्यत्वं मौनम् आत्मविनिग्रहः भावसंशुद्धिर् इत्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलम् अध्रुवं मूढाग्राहेणात्मनो यत् पीडाया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसम् उदारतम् दातव्यम् इति यद्दानम् हरे कृष्णा am I audible हरे कृष्णा ओके थैंक यू माताजी दातव्यम् इति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलम् उद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसम् उदारतम् ओम तत्सद इति निर्देशो ब्राह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्माद् ओम इति उद्धार्य यज्ञदान तपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तद् इति अनभिसन्धाय फलं यज्ञ तपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च तद् इत्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच् शब्द पार्थयुज्यते यज्ञे तपसि दाने च स्थिति सद् इति चोच्यते कर्म चैव तदार्थीयम् तद् इत्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असद् इत्युच्यते पार्थ न च तत्प्रेत्य नो इह ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम
सप्तदशोऽध्यायः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण राम हरे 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 राम हरे राम हरे राम राम हरे हरे राम हरे राम हरे राम हरे राम हरे राम हरे राम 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 हरे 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 राम राम हरे राम हरे चैप्टर 18 राजेश्वरी माता जी. Yes, chapter 18. Unmute Mataji. ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश हृदकेशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहस्तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् न कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव न त्याग सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागित्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागीनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तदा कर्तां करणं च पृथग्विधं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्ताराम् आत्मानं केवलं तु यः पश्यत्य कृत्य बुद्धित्वान् न स पश्यति दुर्मतिः। यस्य नाहं कृतो भावः बुद्धिर्यस्य न लिप्यते अत्वापि स इमल्लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा ज्ञानं ज्ञेयं ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधा कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसाङ्ख्याने यथावच्छृणुतान्यपि। सर्वभूतेषु येनैकं भावमव्ययवीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं। यत्तु कृष्णवदे कस्मिन् कार्ये सक्तमहैतुकम्
अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषितकृतम् अपलप्रेप्सुना कर्म यत्तत्सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गोऽनहं वादी धृत्युस्ताः समन्वितः सिद्ध्य सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फल प्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षा शोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानामशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिस्था पार्थ सात्विकी यया धर्ममधर्मं च कार्यमेव च अयथावत् प्रजानाति बुद्धिस्था पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिस्था पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिस्था पार्थ सात्विकी यया तु धर्म कामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिस्था पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधाः धृतिस्था तामसी मता सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतं यदग्रे चानुबन्धे च शुकं मोहनमात्मनः निद्रालस्य प्रमातो दोत्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः तत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्रह्मणा क्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणैः शमो दमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजोधृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजं कृषि गौरक्ष वाणिज्यं वैश्यकर्म स्वभावजं परिचार्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरतसिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मान् स्वनिष्ठितात् स्वभावानियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भ हि दोषेण धूमेनाग्निरिवावृताः असक्त बुद्धिः सर्वत्र जितात्मा विगत स्पृहः नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या अपरा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च
शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ व्युदस्य च विभक्तसेवी लघ्वाशी यतवाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारबलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्मम शान्तः ब्रह्मा भूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न काङ्क्षति सम सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मामाभिजानाति मा यावान्यश्चास्मि तत्त्वतः ततो मां त्वत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्पराः बुद्धियोगमुपाश्रित्य मच्चित्तस्ततं भव मच्चित्तस्सर्वदुर्गाणि मत्प्रसादात् तारिष्यसि अत चेत्त्वमहङ्कारात् न श्रोष्यति विनङ्क्षसि तदङ्कारमाश्रित्य नयोस्त इति मन्यसे मिथैष व्यवसायस्ते प्रकृतिस्तां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छति निर्मोहात् करिष्यस्य वशोऽपि यतत् ईश्वर सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्यसि शाश्वतम् इति ते ज्ञानमख्यातं गुह्यात् गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वच इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्ता मद्याजि मां नमस्कुरु मामे वैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति या इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयिं परां कृत्वा मामे वैष्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अदेश्यते चया इमं धर्म्यं संवादमानयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननशूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभलोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादन्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममोश्रशम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् इमं गुह्यतमं परम् योगं योगेश्वरात् कृष्णा साक्षात् कथयतस्त्वयं राजन् संस्मृत्य संवादमिमम् केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमध्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मम यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम
ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्णा हरे हरे राम हरे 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 राम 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 हरे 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 राम राम हरे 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 कृष्ण Hare Ram, Hare Ram, Ram Ram, हरे राम राम हरे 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 राम हरे राम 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 हरे हरे राम हरे राम हरे हरे कृष्णा हरे Hare Krishna, Hare Krishna, कृष्णा Hare हरे Ram, हरे Hare हरे Ram, राम Ram हरे Ram, राम राम Krishna, राम Hare Krishna, Hare Ram, Hare राम Ram, हरे राम हरे राम हरे कृष्णा हरे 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 राम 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 हरे राम राम हरे राम हरे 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 राम हरे राम कृष्ण राम हरे राम कृष्ण हरे कृष्ण हरे कृष्ण Ram हरे Ram, हरे Ram हरे Hare राम हरे राम Hare राम Krishna, राम Krishna, Hare Ram. हरे राम हरे everyone for taking active participation in Bhagavad Gita Shloka recitation. Venkat Ramana and Madhu Taneja, they have raised the hands. They have any question to ask, or I would like to know about it. I will unmute, please wait. हरे कृष्ण माता जी। मैंने सिर्फ माता जी। इसलिए करा था, बीच में एक अध्याय में बहुत आवाज नहीं आ रही थी, तो मैंने सोचा कोई प्रॉब्लम है तो मैं पढ़ दूंगी। हाँ, वो प्रॉब्लम हो गई थी इसलिए हो गया माता जी जी। जी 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 माता जी, मैंने इसलिए हैंड रेज किया था। ओके आई कैन रीड। ओके ओके। हरे कृष्ण। धन्यवाद। हरे कृष्ण। सभी को मैं विनंती करती हूँ कि जिनको भी पार्टिसिपेट करना है तो आप अपना ऑडियो जानवी माता जी को नहीं तो देविका शेट्टी माता जी को पोस्ट कीजिए ताकि आपको चांस मिले अगले एकादशी के दिन रेसिटेशन करने के लिए। Those who are interested can participate for next Ekadashi and send their audios to Janvi Shri Mataji so that you can get the chance for the recitation. Second thing I would like to tell is those who have got chance and can't attend it, please get it confirmed to Janvi Shri Mataji. Tell her that if you are not available on the same day, she can allot to some other. So we will give them the chance. So I request all of you that you get a chance again and do a very good seva for the Lord. I am very much thankful. Second, I am thankful to our Namanishta Das Prabhuji. I will mute everyone 1 minute. I am thanks to Namanishta Das Prabhuji Mangaluru. He has given us we are taking the advantage of doing this seva on his from him because he is giving us the seva. Even all the Prabhujis and Matajis who had taken pains for doing this session, the class session, as well as the Devika Mataji and Janvi Mataji, as well as Nagvedi Mataji and Chitra Mataji. So may Lord bless all of us, and again we'll come with the sevas. And thank you very much. We'll recite 3 times the Maha Mantra and we'll end here. Thank you very much. Hare Krishna. I will unmute everyone. 1 minute. Hare Krishna, Krishna Krishna, Hare Ram, Hare Ram, Ram Ram, Hare Hare. Ram, Hare Ram, Ram Ram, Hare Hare. Hare Krishna, Hare Krishna, Hare Krishna, Ram Ram, Hare Hare. Krishna Hare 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 Rama Rama Hare Ram Hare Krishna. Mataji, can I ask something? Yes, who wants to ask? Sare, I want to ask something. You can ask, Prabhuji. Hare Krishna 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 Hare Hare Ram Ram Krishna Hare Krishna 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 Hare Ram. Prabhuji, you would like unmute? Swati Mataji, I have one request to the organizer, also the all recitals, that if the recital recite slowly, then many people like us can participate and also recite it together. Some are going very fast. We cannot even do 20% of that speed. It will be a good thing if then we can really enjoy the whole recitation as well as participate in the recitation ourselves. Please request on our behalf to all the recitals. Yeah. Thank you, Swati Mataji.
Thank you. Hare Krishna. Hare Krishna. Hare Krishna. Now we are ending the session. Thank you so much.